नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। सामूहिकमाध्यमद्वारा प्रशस्तिं प्राप्तः टान्सानियन् देशीयः गायकश्च किलि पोल् केरळराज्यम् आगतवान्। कोच्चि नगर्यां लुलु माल् व्यापारसमुच्चये समागतं तम् आराधकाः आवेशपूर्वं स्वीकृतवन्तः। स्वयं लिप्सिंग् रील्स् वीडियो द्वारा अतिप्रशस्तः भवति। केरळचलच्चित्रमेखलायाम् अभिनेतुम् अस्य अवसरः लब्धश्च। केरळयुवतीं विवाहं कर्तुम् अभिलषति इति सः स्वस्य मनोगतं प्रकटितवान्। दशमः सत्यजित् रे फिल्म् संघस्य अङ्गीकारः पुरस्कारश्च प्रशस्त चलचित्र संविधायकः अडूर् गोपालकृष्ण महोदयः सम्मानितवान्। साहित्य पुरस्कारेण केपी सुधीरा, सिनेमा पुरस्कारेण छायाग्राहकः वी कुमार महोदयश्च समादृतौ। डॉक्टर जॉर्ज ओणक्कूर् प्रशस्तिपत्रं पठति स्म। श्री प्रभावर्मा महोदयः सुवर्णवस्त्रं प्रावृणोत् च। धन्यवादः।